पिञ्चावतंसरचनोचितकेशपाशे पीनस्तनीनयनपङ्कजपूजनीये चन्द्रारविन्दविजयोद्यतवक्त्रबिम्बे चापल्यमेति नयनं तव शैशवे नः त्वच्छैशवं त्रिभुवनाद्भुतमित्यवैमि यच्चापलं च मम वागविवादगम्यं तत्किं करोमि विरणन्मुरलीविलास मुग्धं मुकाम्बुजमुदीक्षितुमीक्षणाभ्याम् पर्याचितामृतरसानि पदार्थभङ्गी फल्गुनिवल्कितविशालविलोचनानि बाल्याधिकानि मदवल्लभभावितानि भावे लुठन्ति सुदृशां तव जल्पितानि पुनः प्रसन्नेन मुखेन्दुतेजसा पुरोवतीर्णस्य कृपामहाम्बुधेः तदेव लीलामुरलीरवामृतं समाधिविघ्नाय कदा नु मे भवेत् भावेन मुग्धचपलेन विलोकनेन मन्मानसे किमपि चापलमुद्वहन्तं लोलेन लोचनरसायनमीक्षणेन लीलाकिशोरमुपगुह्यतुमुत्सुकोऽस्मि।